सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। कदाचित् कश्चन बालकः आकाशम् अपश्यत्। विशालः आकाशः। तस्य आधारः एव न दृश्यते। निराधारः आकाशः यदि पतेत् तर्हि मम का गतिः इति चिन्तयन् आगतं तस्य मनसि। यदि अरण्यं गच्छेयं तर्हि वृक्षाः मदुपरि आकाशपतनं निवारयेयुः इति चिन्तयन् सः अरण्यं प्रति अगच्छत्। अरण्ये कश्चन सन्यासी दृष्टः। बालकः तं नमस्कृत्य स्वस्य चिन्तनं निवेदितवान्। सर्वं श्रुत्वा मन्दहासं प्रकटय्य तं बालकम् अन्यं ग्रामम् अनयत् सन्यासी। तावता बालकः बुभुक्षाप्राप्तः आसीत्। ग्रामे भिक्षायाचनं कृत्वा आहारं प्राप्य बुभुक्षां निवारय इति असूचयत् सन्यासी। बालकः भिक्षायाचनाय गतः। भिक्षायाचनं कुर्वता भवता किं लज्जा न अनुभूयते इति अपृच्छन् केचन। किमपि न दीयते, गच्छ इति अतर्जयन् अन्ये केचन। अपरे केचन तु द्वारमेव न उद्घाटितवन्तः। एतादृशान् प्रतिस्पन्दान् प्राप्य नितरां खिन्नः बालः म्लानवदनः सन् ततः प्रस्थितवान्। तावता ग्रामात् बहिः कश्चन उटजः तेन दृष्टः। तम् उपसर्प्य भिक्षाम् अयाचयत् सः। गृहस्य अन्तः काचित् माता शिशुं स्तन्यं पाययती आसीत्। क्षणं प्रतीक्षस्व वत्सा, एषाहम् आगता इति मृदुस्वरेण अवदत् सा। क्षणानन्तरं बहिः आगत्य बालाय प्रीत्या भोजनं दत्तं तया। भोजनं समाप्य तस्यै हार्दभावेन कृतज्ञतां समर्प्य ततः निर्गतवान् बालः। सन्यासिनम् उपसर्प्य स्वस्य अनुभवम् अश्रावयत् बालः। तदा सन्यासिना उक्तम्, आकाशः आधाररहितः इति उक्तं ननु त्वया? वस्तुतः तया मात्रा यादृशं प्रेमं दर्शितं तादृशं प्रेमवात्सल्यं परोपकारः दया करुणा सौहार्दभावः इत्यादयः सद्गुणाः एव आकाशस्य आधाराः। एते गुणाः यावत् लोके तिष्ठेयुः तावत् आकाशस्य पतनं न सम्भविष्यति इति। सन्यासिनः वचनं श्रुतवतः बालस्य मनः निश्चिन्तं जातम्। त्वया अपि एतादृशाः गुणाः आत्मसाक्षात्करणीयाः इति बोधयित्वा तं गृहं प्रति प्रेषितवान् सन्यासी।